तो अस्मात् सुभद्रा चन्द्रमानसो जातश्चक्षुः सूर्यो आदायात् शोभद्राद्वायश्च प्राणश्चामोघ नरनीराजायात् धर्मान्
कुबेराय वैश्रवणाय महाराजाय नमः। ओम विषवादश्चक्षुरो तत्विषवादो मोघो विषवादो नाभूरो तत्विषवादस्तात् सप्ताहृदया नानादेशं तात्तरैं ध्यानाभूमि जानायन्ते वातेता। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम भागीरथ्यै विद्महे तन्नपुत्रे धीमहि तन्नो गङ्गे प्रचोदयात्। अंजनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तो विहारा परमेश्वरी भगवती भागीरथ्यै वन्द्यादेव्यै नमः। मन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि। यानि च पापानि जन्मानि करुणानि च तानि सर्वाणि नश्यन्तो प्रदक्षिणां पदे पदे। नमः सर्वैदार्धाय जगदार्धाय हेतवे साष्टाङ्गोऽयं प्रणामस्ते प्रियन्ते नमया कृतः साष्टाङ्ग नमस्काराः समर्पयामि। संकीर्तनम् हर हर वन्दे हर वन्दे पावनी वन्दे मोक्षदायिनी वन्दे गुरुदेव भगवान की नमः पार्वती हर हर महादेव काले वरदतु भरजत्यः पृथिवी तस्यशालिनी लोकोऽयं शोभरहितो ब्राह्मणाः सन्तु देवयाः स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शिवमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।